घोर रूपे महारावे सर्वशत्रु भयंकरी भक्तिभ्यो वरदे देवी त्राहि मां शरणागतम् ॐ सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाडे पाप हरे देवी त्राहि मां शरणागतम् जटाजूट समायुक्ते लोलजीवन्तकारिणी धृतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्य क्रोधधरे रूपे चण्डरूपे नमोऽस्तुते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं ह्रुं ह्रुं कामये देवी बली होम प्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कविं त्वं देहि देहि मे मूढत्वं च हरे देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्द्व वन्दिते करुणामयी तारे ताराधिनाथासे त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दश्यां नवम्यां य पठे नरः षड्मासे सिद्धिमाप्नोति नात्र कार्या विचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनं विद्यार्थी लभते विद्यां विद्यां तर्कव्याकरणादिकम् इदं श्रोतं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडायां वापि संग्रामे जाडे दाने तथा भये य इदं पठति श्रोतं शुभं तस्य न संशयः इति प्रणवस्तुत्वा च योनिमुद्रा प्रदर्शयेत् इति नीलसरस्वती स्तोत्रम् सम्पूर्णम्।